ஆன்மீகம் ஆனந்தம் சேனலுக்கு உங்களை அன்போடு வரவேற்கிறேன். சகல ஐஸ்வர்யங்களை அள்ளித்தரும் சௌந்தர்ய லஹரியில் 41 முதல் 50 வரையிலான ஸ்லோகங்களை மட்டும் இந்த பதிவில் நாம் பார்க்கலாம். ஸ்ரீ குருப்யோ நமஹ. தவாதாரே மூலே சகசமயயா லாஸ்ய பரயா நவாத்மானம் மன்யே நவரச மகாதாண்டவநடம் உபாभ्यां एताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां यज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्चायाचुरनशबलं चन्द्रशकलं धनुःसौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिनाम् तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परीवाहस्रोतः सरनरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विषां बृन्दैः बन्दी कृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभषस्त्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मीरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ती स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मितः सुधालेपस्यूतेः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाभुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते। कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम्. ஆதிசங்கரர் ஸ்ரீமாத்ரே நமஹ. கேட்கும் போதும் துதிக்கும் போதும் நம் இல்லங்களில் எப்பொழுதும் மகாலட்சுமி கட்டாட்சம் நிறைந்து இருக்கும். மேலும் சகல ஐஸ்வர்யங்களும் கிடைக்கப் பெறுவோம். இது போன்ற ஸ்லோகங்களுக்கும் ஆன்மீக விஷயங்களுக்கும் மறக்காம நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையை பிறக்கட்டும். நன்றி, வணக்கம்.